श्री व्यास प्रोक्तं सूर्य हृदय स्तोत्र। व्यास उवाच अथोपतिष्ठेदादित्य मुदयन्तं समाहितः मंत्रेस्तु विविधे सौरै ऋग्यजुः साम संभवे उपस्थाय महायोगं देवदेवं दिवाकरं कुरवीत प्रणतिं भूमौ मूर्ध्ना तेनैव मंत्रतः। ओम खद्योताय च शान्ताय कारणत्रय हेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे त्वमेव ब्रह्म परम मापो ज्योतिरसोऽमृतं भूर्भुवः स्वस्त्वमोङ्कारः शर्वरुद्रः सनातनः पुरुषः सन्महोऽन्तस्थं प्रणमामि कपरदिनं त्वमेव विश्वं बहुधा जातयज्जायते च यत नमो रुद्राय सूर्याय त्वामहं शरणं गतः प्रचेतसे नमस्तुभ्यं नमो मीढुष्टमायते नमो नमस्ते रुद्राय त्वामहं शरणं गतः हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः अंबिकापतये तुभ्यं उमायाः पतये नमः नमोस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने विलोहिताय भर्गाय सहस्राक्षाय ते नमः नमो हंसाय ते नित्य मादित्याय नमोस्तु ते नमस्ते वज्रहस्ताय त्र्यंबकाय नमो नमः प्रपद्ये त्वां विरूपाक्षं महान्तं परमेश्वरं हिरण्मये गृहे गुप्त मात्मानं सर्वदेहिनां नमस्यामि परम ज्योतिर ब्रह्माणं त्वां परां गतिं विश्वं पशुपतिं भीमं नरनारी शरीरिणं नमः सूर्याय रुद्राय भास्वते परमेष्ठिने उग्राय सर्वभक्षाय त्वां प्रपद्ये सदैव हि एतद्वै सूर्यहृदयं जप्त्वा स्तौमनुत्तमं प्रातः कालेऽथ मध्याह्ने नमस्कुर्याद्दिवाकरम् इदं पुत्राय शिष्याय धार्मिकाय द्विजातये प्रदेयं सूर्यहृदयं ब्रह्मणा तु प्रदर्शितं सर्वपापप्रशमनं वेदसारसमुद्भवं ब्राह्मणानां हितं पुण्यं वृषिसङ्गैर्निषेवितम् अथागम्य गृहं विप्रः समाचम्य यथाविधि प्रज्वाल्य विहिनीं विधिवा जुहुयाज्जातवेदसं ऋत्विकपुत्रोऽथ पत्नी वा शिष्यो वापि सहोदरः प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि पवित्रपाणिः पोतात्मा शुक्लाम्बरधरः शुचिः अनन्यमानसो वहनिं जुहुयात् संयतेन्द्रियः। श्री आदित्याष्टकम् उदयाद्रिमस्तकमहामणिं लसत् कमलाकरैकसुहृदं महोजसं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनं तिमिरापहारनिरतं निरामयं निजरागरञ्जितजगत्त्रयं विभुं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनं दिनरात्रिभेदकरमद्भुतं परं सुरवृन्दसस्तुतचरित्रमव्ययं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनं श्रुतिसारपारमजरामयं परं रमणीयविग्रहमुदग्रोरोचिसं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनं शुकपक्ष्यतुण्डसदृशा विश्वमण्डलम् अचलावरोह परिगीतसाहसं गदपङ्कशोषणमघोघनाशनं
शरणं गतोऽस्मिरविमंशुमालिनं श्रुतितत्त्वगम्यखिलाक्षिगोचरं जगदेकदीपमुदयास्तरागिणं गदपङ्कशोषणमघोगनाशनं शरणं गतोऽस्मिरविमंशुमालिनं श्रितभक्तवत्सलमशेषकलमशं शयहेतुमक्षयफलप्रदायिनं गदपङ्कशोषणमघोगनाशनं शरणं गतोऽस्मिरविमंशुमालिनम् अहमन्वहं सतुरगक्षताटवी शतकोटिहालकममहामहीधनं गदपङ्कशोषणमघोगनाशनं शरणं गतोऽस्मिरविमंशुमालिनम् अथोपतिष्ठेदादित्य मुदयन्तं समाहितः मन्त्रेस्तु विविधे सौरै ऋग्यजुः संभवे उपस्थाय महायोगं देवदेवं दिवाकरं कुरवीत प्रणतिं भूमौ मूर्ध्ना तेनैव मन्त्रतः ॐ खद्योताय च शान्ताय कारणत्रयहेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे त्वमेव ब्रह्म परम मापो ज्योतिरसोऽमृतं भूर्भुवः स्वस्त्वमोङ्कारः शर्वरुद्रः सनातनः पुरुषः सन्महोऽन्तस्थं प्रणमामि कपरदिनं त्वमेव विश्वं बहुधा जातयज्जायते च यत् नमो रुद्राय सूर्याय त्वामहं शरणं गतः प्रचेतसे नमस्तुभ्यं नमो मीढुष्टमायते नमो नमस्ते रुद्राय त्वामहं शरणं गतः हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः अम्बिकापतये तुभ्यं उमायाः पतये नमः नमोऽस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने विलोहिताय भर्गाय सहस्राक्षाय ते नमः नमो हंसाय ते नित्यमादित्याय नमोऽस्तु ते नमस्ते वज्रहस्ताय त्र्यंबकाय नमो नमः प्रपद्ये त्वां विरूपाक्षं महान्तं परमेश्वरं हिरण्मये गृहे गुप्तमात्मानं सर्वदेहिनां नमस्यामि परम ज्योतिर्ब्रह्माणं त्वां परां गतिं विश्वं पशुपतिं भीमं नरनारी शरीरिणं नमः सूर्याय रुद्राय भास्वते परमेष्ठिने उग्राय सर्वभक्षाय त्वां प्रपद्ये सदैव हि एतद्वै सूर्यहृदयं जप्त्वा स्तौमनुत्तमं प्रातः कालेऽथ मध्याह्ने नमस्कुर्याद्दिवाकरम् इदं पुत्राय शिष्याय धार्मिकाय द्विजातये प्रदेयं सूर्यहृदयं ब्रह्मणा तु प्रदर्शितं सर्वपापप्रशमनं वेदसारसमुद्भवं ब्राह्मणानां हितं पुण्यं मृषिसङ्गैर्निषेवितम् अथागम्य गृहं विप्रः समाचम्य यथाविधि प्रज्वाल्य विहिनीं विधिवा जुहुयाज्जातवेदसं ऋत्विकपुत्रोऽथ पत्नी वा शिष्यो वापि सहोदरः प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि पवित्रपाणिः पोतात्मा शुक्लाम्बरधरः शुचिः अनन्यमानसो वहनिं जुहुयात् संयतेन्द्रियः श्री आदित्याष्टकम् उदयाद्रिमस्तकमहामणिं लसत् कमलाकरैकसुहृदं महोजसं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनं तिमिरापहारनिरतं निरामयं निजरागरञ्जितजगत्त्रयं विभुं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनं दिनरात्रिभेदकरमद्भुतं परं
सुरवृंद संस्तुत चरित्रमव्ययम् गदपङ्कशोषणमघोघनाशनम् शरणं गतोऽस्मि रविमंशुमालिनम् श्रुतिसारपारमजरामयं परम् रमणीय विग्रहमुदग्रो रोचिसम् गदपङ्कशोषणमघोघनाशनम् शरणं गतोऽस्मि रविमंशुमालिनम् शुकपक्ष्यतुण्डसदृशा विश्वमण्डलम् अचलावरोह परिगीत साहसम् गदपङ्कशोषणमघोघनाशनम् शरणं गतोऽस्मि रविमंशुमालिनम् श्रुतितत्त्वगम्यखिलाक्षिगोचरम् जगदेकदीपमुदयास्तरागिणम् गदपङ्कशोषणमघोघनाशनम् शरणं गतोऽस्मि रविमंशुमालिनम् श्रितभक्तवत्सलमशेषकलमशयहेतुमक्षयफलप्रदायिनम् गदपङ्कशोषणमघोघनाशनम् शरणं गतोऽस्मि रविमंशुमालिनम् अहमन्वहं सतुरगक्षताटवी शतकोटिहालकममहामहीधनम् गदपङ्कशोषणमघोघनाशनम् शरणं गतोऽस्मि रविमंशुमालिनम् अथोपतिष्ठेदादित्य मुदयन्तं समाहितः मन्त्रेस्तु विविधे सौरै ऋग्यजुः संभवे उपस्थाय महायोगं देवदेवं दिवाकरं कुरवीत प्रणतिं भूमौ मूर्ध्ना तेनैव मन्त्रतः ॐ खद्योताय च शान्ताय कारणत्रयहेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे त्वमेव ब्रह्म परम मापो ज्योतिरसोऽमृतम् भूर्भुवः स्वस्त्वमोङ्कारः शर्वरुद्रः सनातनः पुरुषः सन्महोऽन्तस्थं प्रणमामि कपरदिनम् त्वमेव विश्वं बहुधा जातयज्जायते च यत नमो रुद्राय सूर्याय त्वामहं शरणं गतः प्रचेतसे नमस्तुभ्यं नमो मीढुष्टमायते नमो नमस्ते रुद्राय त्वामहं शरणं गतः हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः अंबिकापतये तुभ्यं उमायाः पतये नमः नमोस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने विलोहिताय भर्गाय सहस्राक्षाय ते नमः नमो हंसाय ते नित्य मादित्याय नमोस्तु ते नमस्ते वज्रहस्ताय त्र्यंबकाय नमो नमः प्रपद्ये त्वां विरूपाक्षं महान्तं परमेश्वरं हिरण्मये गृहे गुप्त मात्मानं सर्वदेहिनां नमस्यामि परम ज्योतिर ब्रह्माणं त्वां परां गतिं विश्वं पशुपतिं भीमं नरनारी शरीरिणं नमः सूर्याय रुद्राय भास्वते परमेष्ठिने उग्राय सर्वभक्षाय त्वां प्रपद्ये सदैव हि एतद्वै सूर्यहृदयं जप्त्वा स्तौमनुत्तमं प्रातः कालेऽथ मध्याह्ने नमस्कुर्याद्दिवाकरम् इदं पुत्राय शिष्याय धार्मिकाय द्विजातये प्रदेयं सूर्यहृदयं ब्रह्मणा तु प्रदर्शितं सर्वपापप्रशमनं वेदसारसमुद्भवं ब्राह्मणानां हितं पुण्यं वृषिसङ्गैर्निषेवितम् अथागम्य गृहं विप्रः समाचम्य यथाविधि प्रज्वाल्य विहिनीं विधिवा जुहुयाज्जातवेदसं ऋत्विकपुत्रोऽथ पत्नी वा शिष्यो वापि सहोदरः प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि पवित्रपाणिः पोतात्मा शुक्लाम्बरधरः शुचिः अनन्यमानसो वहनिं
जुहुयात् संयतेन्द्रियः। श्री आदित्याष्टकम् उदयाद्रिमस्तकमहामणिं लसत् कमलाकरेकसुहृदं महोजसं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनं तिमिरापहारनिरतं निरामयं निजरागरञ्जितजगत्त्रयं विभुं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनं दिनरात्रिभेदकरमद्भुतं परं सुरवृन्दसस्तुतचरित्रमव्ययं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनं श्रुतिसारपारमजरामयं परं रमणीयविग्रहमुदग्रो रोचिसं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनं शुकपक्ष्यतुण्डसदृशा विश्वमण्डलम् अचलावरोह परिगीतसाहसं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनं श्रुतितत्त्वगम्यखिलाक्षिगोचरं जगदेकदीपमुदयास्तरागिणं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनं श्रितभक्तवत्सलमशेषकलमषं क्षयहेतुमक्षयफलप्रदायिनं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनम् अहमन्वहं सतुरगक्षताटवी शतकोटिहालकममहामहीधनं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनम् अथोपतिष्ठेदादित्य मुदयन्तं समाहितः मन्त्रेस्तु विविधे सौरै ऋग्यजुःसामसम्भवे उपस्थाय महायोगं देवदेवं दिवाकरं कुरवीत प्रणतिं भूमौ मूर्ध्ना तेनैव मन्त्रतः ॐ खद्योताय च शान्ताय कारणत्रयहेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे त्वमेव ब्रह्म परम मापो ज्योतिरसोऽमृतं भूर्भुवः स्वस्त्वमोङ्कारः शर्वरुद्रः सनातनः पुरुषः सन्महोऽन्तस्थं प्रणमामि कपरदिनं त्वमेव विश्वं बहुधा जातयज्जायते च यत् नमो रुद्राय सूर्याय त्वामहं शरणं गतः प्रचेतसे नमस्तुभ्यं नमो मीढुष्टमायते नमो नमस्ते रुद्राय त्वामहं शरणं गतः हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः अम्बिकापतये तुभ्यं उमायाः पतये नमः नमोऽस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने विलोहिताय भर्गाय सहस्राक्षाय ते नमः नमो हंसाय ते नित्यमादित्याय नमोऽस्तु ते नमस्ते वज्रहस्ताय त्र्यंबकाय नमो नमः प्रपद्ये त्वां विरूपाक्षं महान्तं परमेश्वरं हिरण्मये गृहे गुप्तमात्मानं सर्वदेहिनां नमस्यामि परम ज्योतिर्ब्रह्माणं त्वां परां गतिं विश्वं पशुपतिं भीमं नरनारी शरीरिणं नमः सूर्याय रुद्राय भास्वते परमेष्ठिने उग्राय सर्वभक्षाय त्वां प्रपद्ये सदैव हि एतद्वै सूर्यहृदयं जप्त्वा स्तौमनुत्तमं प्रातः कालेऽथ मध्याह्ने नमस्कुर्याद्दिवाकरम् इदं पुत्राय शिष्याय धार्मिकाय द्विजातये प्रदेयं सूर्यहृदयं ब्रह्मणा तु प्रदर्शितं सर्वपापप्रशमनं
वेदसार समुद्भवं ब्राह्मणानां हितं पुण्यं मृषिसङ्गैर्निषेवितम् अथागम्य गृहं विप्रः समाचम्य यथाविधि प्रज्वाल्य विहिनीं विधिवा जुहुयाज्जातवेदसं ऋत्विकपुत्रोऽथ पत्नी वा शिष्यो वापि सहोदरः प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि पवित्रपाणिः पोतात्मा शुक्लाम्बरधरः शुचिः अनन्यमानसो वहनिं जुहुयात् संयतेन्द्रियः। श्री आदित्याष्टकम् उदयाद्रिमस्तकमहामणिं लसत् कमलाकरैकसुहृदं महोजसं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनं तिमिरापहारनिरतं निरामयं निजरागरञ्जितजगत्त्रयं विभुं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनं दिनरात्रिभेदकरमद्भुतं परं सुरवृन्दसंस्तुतचरित्रमव्ययं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनं श्रुतिसारपारमजरामयं परं रमणीयविग्रहमुदग्रो रोचिसं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनं शुकपक्ष्यतुण्डसदृशा विश्वमण्डलम् अचलावरोह परिगीतसाहसं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनं श्रुतितत्त्वगम्यखिलाक्षिगोचरं जगदेकदीपमुदयास्तरागिणं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनं श्रितभक्तवत्सलमशेषकलमषं शयहेतुमक्षयफलप्रदायिनं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनं अहमन्वहं सतुरगक्षताटवी शतकोटिहालकममहामहीधनं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनम् अथोपतिष्ठेदादित्य मुदयन्तं समाहितः मन्त्रेस्तु विविधे सौरै ऋग्यजुः संभवे उपस्थाय महायोगं देवदेवं दिवाकरं कुरवीत प्रणतिं भूमौ मूर्ध्ना तेनैव मन्त्रतः ओम खद्योताय च शान्ताय कारणत्रय हेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे त्वमेव ब्रह्म परम मापो ज्योतिरसोऽमृतं भूर्भुवः स्वस्त्वमोङ्कारः शर्वरुद्रः सनातनः पुरुषः सन्महोऽन्तस्थं प्रणमामि कपरदिनं त्वमेव विश्वं बहुधा जातयज्जायते च यत् नमो रुद्राय सूर्याय त्वामहं शरणं गतः प्रचेतसे नमस्तुभ्यं नमो मीढुष्टमायते नमो नमस्ते रुद्राय त्वामहं शरणं गतः हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः अंबिकापतये तुभ्यं उमायाः पतये नमः नमोस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने विलोहिताय भर्गाय सहस्राक्षाय ते नमः नमो हंसाय ते नित्य मादित्याय नमोस्तुते नमस्ते वज्रहस्ताय त्र्यंबकाय नमो नमः प्रपद्ये त्वां विरूपाक्षं महान्तं परमेश्वरं हिरण्मये गृहे गुप्तमात्मानं सर्वदेहिनां नमस्यामि परम ज्योतिर ब्रह्माणं त्वां परां गतिं विश्वं पशुपतिं भीमं
नरनारी शरीरिणं नमः सूर्याय रुद्राय भास्वते परमेष्ठिने उग्राय सर्वभक्षाय त्वां प्रपद्ये सदैव हि एतद्वै सूर्यहृदयं जप्त्वा स्तवमनुत्तमं प्रातः कालेऽथ मध्याह्ने नमस्कुर्याद्दिवाकरम् इदं पुत्राय शिष्याय धार्मिकाय द्विजातये प्रदेयं सूर्यहृदयं ब्रह्मणा तु प्रदर्शितं सर्वपापप्रशमनं वेदसारसमुद्भवं ब्राह्मणानां हितं पुण्यं वृषिसङ्गैर्निषेवितम् अथागम्य गृहं विप्रः समाचम्य यथाविधि प्रज्वाल्य विहिनीं विधिवा जुहुयाज्जातवेदसं ऋत्विकपुत्रोऽथ पत्नी वा शिष्यो वापि सहोदरः प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि पवित्रपाणिः पोतात्मा शुक्लाम्बरधरः शुचिः अनन्यमानसो वहनिं जुहुयात् संयतेन्द्रियः श्री आदित्याष्टकम् उदयाद्रिमस्तकमहामणिं लसत् कमलाकरैकसुहृदं महोजसं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनं तिमिरापहारनिरतं निरामयं निजरागरञ्जितजगत्त्रयं विभुं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनं दिनरात्रिभेदकरमद्भुतं परं सुरवृन्दसंस्तुतचरित्रमव्ययं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनं श्रुतिसारपारमजरामयं परं रमणीयविग्रहमुदग्रो रोचिसं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनं शुकपक्ष्यतुण्डसदृशा विश्वमण्डलम् अचलावरोह परिगीतसाहसं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनं श्रुतितत्त्वगम्यखिलाक्षिगोचरं जगदेकदीपमुदयास्तरागिणं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनं श्रितभक्तवत्सलमशेषकलमषं क्षयहेतुमक्षयफलप्रदायिनं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनम् अहमन्वहं सतुरगक्षताटवी शतकोटिहालकममहामहीधनं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनम् अथोपतिष्ठेदादित्य मुदयन्तं समाहितः मन्त्रैस्तु विविधे सौरै ऋग्यजुःसामसम्भवे उपस्थाय महायोगं देवदेवं दिवाकरं कुरवीत प्रणतिं भूमौ मूर्ध्ना तेनैव मन्त्रतः ॐ खद्योताय च शान्ताय कारणत्रयहेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे त्वमेव ब्रह्म परम मापो ज्योतिरसोऽमृतं भूर्भुवः स्वस्त्वमोङ्कारः शर्वरुद्रः सनातनः पुरुषः सन्महोऽन्तस्थं प्रणमामि कपरदिनं त्वमेव विश्वं बहुधा जातयज्जायते च यत् नमो रुद्राय सूर्याय त्वामहं शरणं गतः प्रचेतसे नमस्तुभ्यं नमो मीढुष्टमायते नमो नमस्ते रुद्राय त्वामहं शरणं गतः हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः अंबिकापतये तुभ्यं उमायाः पतये नमः नमोस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने
विलोहिताय भर्गाय सहस्राक्षाय ते नमः नमो हंसाय ते नित्य मादित्याय नमोस्तुते नमस्ते वज्रहस्ताय त्र्यंबकाय नमो नमः प्रपद्ये त्वां विरूपाक्षं महान्तं परमेश्वरं हिरण्मये गृहे गुप्तमात्मानं सर्वदेहिनां नमस्यामि परम ज्योतिर ब्रह्माणं त्वां परां गतिं विश्वं पशुपतिं भीमं नरनारी शरीरिणं नमः सूर्याय रुद्राय भास्वते परमेष्ठिने उग्राय सर्वभक्षाय त्वां प्रपद्ये सदैव हि एतद्वै सूर्यहृदयं जप्त्वा स्तवमनुत्तमं प्रातः कालेऽथ मध्याह्ने नमस्कुर्याद् दिवाकरम् इदं पुत्राय शिष्याय धार्मिकाय द्विजातये प्रदेयं सूर्यहृदयं ब्रह्मणा तु प्रदर्शितं सर्वपापप्रशमनं वेदसारसमुद्भवं ब्राह्मणानां हितं पुण्यं मृषिसङ्गैर्निषेवितम् अथागम्य गृहं विप्रः समाचम्य यथाविधि प्रज्वाल्य विहिनीं विधिवा जुहुयाज्जातवेदसं ऋत्विकपुत्रोऽथ पत्नी वा शिष्यो वापि सहोदरः प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि पवित्रपाणिः पोतात्मा शुक्लाम्बरधरः शुचिः अनन्यमानसो वहनिं जुहुयात् संयतेन्द्रियः श्री आदित्याष्टकम् उदयाद्रिमस्तकमहामणिं लसत् कमलाकरैकसुहृदं महोजसं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनं तिमिरापहारनिरतं निरामयं निजरागरञ्जितजगत्त्रयं विभुं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनं दिनरात्रिभेदकरमद्भुतं परं सुरवृन्दसस्तुतचरित्रमव्ययं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनं श्रुतिसारपारमजरामयं परं रमणीयविग्रहमुदग्रोरोचिसं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनं शुकपक्ष्यतुण्डसदृशा विश्वमण्डलम् अचलावरोह परिगीतसाहसं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनं श्रुतितत्त्वगम्यखिलाक्षिगोचरं जगदेकदीपमुदयास्तरागिणं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनं श्रितभक्तवत्सलमशेषकलमषं शयहेतुमक्षयफलप्रदायिनं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनं अहमन्वहं सतुरगक्षताटवी शतकोटिहालकममहामहीधनं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनं अथोपतिष्ठेदादित्य मुदयन्तं समाहितः मन्त्रेस्तु विविधे सौरै ऋग्यजुः संभवे उपस्थाय महायोगं देवदेवं दिवाकरं कुरवीत प्रणतिं भूमौ मूर्ध्ना तेनैव मन्त्रतः ओम खद्योताय च शान्ताय कारणत्रयहेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे त्वमेव ब्रह्म परम मापो ज्योतिरसोऽमृतं भूर्भुवः स्वस्त्वमोङ्कारः शर्वरुद्रः सनातनः पुरुषः सन्महोऽन्तस्थं प्रणमामि कपरदिनं त्वमेव विश्वं बहुधा
जातयज्जायते च यत नमो रुद्राय सूर्याय त्वामहं शरणं गतः प्रचेतसे नमस्तुभ्यं नमो मीढुष्टमायते नमो नमस्ते रुद्राय त्वामहं शरणं गतः हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः अंबिकापतये तुभ्यं उमायाः पतये नमः नमोस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने विलोहिताय भर्गाय सहस्राक्षाय ते नमः नमो हंसाय ते नित्यमादित्याय नमोस्तुते नमस्ते वज्रहस्ताय त्र्यंबकाय नमो नमः प्रपद्ये त्वां विरूपाक्षं महान्तं परमेश्वरं हिरण्मये गृहे गुप्त मात्मानं सर्वदेहिनां नमस्यामि परम ज्योतिर ब्रह्माणं त्वां परां गतिं विश्वं पशुपतिं भीमं नरनारी शरीरिणं नमः सूर्याय रुद्राय भास्वते परमेष्ठिने उग्राय सर्वभक्षाय त्वां प्रपद्ये सदैव हि एतद्वै सूर्यहृदयं जप्त्वा स्तौमनुत्तमं प्रातः कालेऽथ मध्याह्ने नमस्कुर्याद्दिवाकरम् इदं पुत्राय शिष्याय धार्मिकाय द्विजातये प्रदेयं सूर्यहृदयं ब्रह्मणा तु प्रदर्शितं सर्वपापप्रशमनं वेदसारसमुद्भवं ब्राह्मणानां हितं पुण्यं मृषिसङ्गैर्निषेवितम् अथागम्य गृहं विप्रः समाचम्य यथाविधि प्रज्वाल्य विहिनीं विधिवा जुहुयाज्जातवेदसं ऋत्विकपुत्रोऽथ पत्नी वा शिष्यो वापि सहोदरः प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि पवित्रपाणिः पोतात्मा शुक्लाम्बरधरः शुचिः अनन्यमानसो वहनिं जुहुयात् संयतेन्द्रियः श्री आदित्याष्टकम् उदयाद्रिमस्तकमहामणिं लसत् कमलाकरैकसुहृदं महोजसं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनं तिमिरापहारनिरतं निरामयं निजरागरञ्जितजगत्त्रयं विभुं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनं दिनरात्रिभेदकरमद्भुतं परं सुरवृन्दसंस्तुतचरित्रमव्ययं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनं श्रुतिसारपारमजरामयं परं रमणीयविग्रहमुदग्रो रोचिसं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनं शुकपक्षतुण्डसदृशा विश्वमण्डलम् अचलावरोह परिगीतसाहसं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनं श्रुतितत्त्वगम्यखिलाक्षिगोचरं जगदेकदीपमुदयास्तरागिणं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनं श्रितभक्तवत्सलमशेषकलमषं क्षयहेतुमक्षयफलप्रदायिनं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनं अहमन्वहं सतुरगक्षताटवी शतकोटिहालकममहामहीधनं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनं अथोपतिष्ठेदादित्य मुदयन्तं समाहितः मन्त्रैस्तु विविधे सौरै ऋग्यजुःसामसम्भवे उपस्थाय महायोगं देवदेवं दिवाकरं कुरवीत प्रणतिं भूमौ मूर्ध्ना तेनैव मन्त्रतः
ओम खद्योताय च शांताय कारणत्रय हेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे त्वमेव ब्रह्म परम मापो ज्योतिरसोऽमृतं भूर्भुवः स्वस्त्वमोङ्कारः शर्वरुद्रः सनातनः पुरुषः सन्महोऽन्तस्थं प्रणमामि कपरदिनं त्वमेव विश्वं बहुधा जातयज्जायते च यत् नमो रुद्राय सूर्याय त्वामहं शरणं गतः प्रचेतसे नमस्तुभ्यं नमो मीढुष्टमायते नमो नमस्ते रुद्राय त्वामहं शरणं गतः हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः अंबिकापतये तुभ्यं उमायाः पतये नमः नमोस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने विलोहिताय भर्गाय सहस्राक्षाय ते नमः नमो हंसाय ते नित्यमादित्याय नमोस्तुते नमस्ते वज्रहस्ताय त्र्यंबकाय नमो नमः प्रपद्ये त्वां विरूपाक्षं महान्तं परमेश्वरं हिरण्मये गृहे गुप्तमात्मानं सर्वदेहिनां नमस्यामि परम ज्योतिर्ब्रह्माणं त्वां परां गतिं विश्वं पशुपतिं भीमं नरनारी शरीरिणं नमः सूर्याय रुद्राय भास्वते परमेष्ठिने उग्राय सर्वभक्षाय त्वां प्रपद्ये सदैव हि एतद्वै सूर्यहृदयं जप्त्वा स्तौमनुत्तमं प्रातः कालेऽथ मध्याह्ने नमस्कुर्याद्दिवाकरम् इदं पुत्राय शिष्याय धार्मिकाय द्विजातये प्रदेयं सूर्यहृदयं ब्रह्मणा तु प्रदर्शितं सर्वपापप्रशमनं वेदसारसमुद्भवं ब्राह्मणानां हितं पुण्यं वृषिसङ्गैर्निषेवितम् अथागम्य गृहं विप्रः समाचम्य यथाविधि प्रज्वाल्य विहिनीं विधिवा जुहुयाज्जातवेदसं ऋत्विकपुत्रोऽथ पत्नी वा शिष्यो वापि सहोदरः प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि पवित्रपाणिः पोतात्मा शुक्लाम्बरधरः शुचिः अनन्यमानसो वहनिं जुहुयात् संयतेन्द्रियः श्री आदित्याष्टकम् उदयाद्रिमस्तकमहामणिं लसत् कमलाकरैकसुहृदं महोजसं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनं तिमिरापहारनिरतं निरामयं निजरागरञ्जितजगत्त्रयं विभुं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनं दिनरात्रिभेदकरमद्भुतं परं सुरवृन्दसस्तुतचरित्रमव्ययं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनं श्रुतिसारपारमजरामयं परं रमणीयविग्रहमुदग्रो रोचिसं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनं शुकपक्ष्यतुण्डसदृशा विश्वमण्डलम् अचलावरोह परिगीतसाहसं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनं श्रुतितत्त्वगम्यखिलाक्षिगोचरं जगदेकदीपमुदयास्तरागिणं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनं श्रितभक्तवत्सलमशेषकलमषं क्षयहेतुमक्षयफलप्रदायिनं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनं अहमन्वहं सतुरगक्षताटवी
शतकोटिहालकममहामहीधनं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनम् अथोपतिष्ठेदादित्य मुदयन्तं समाहितः मन्त्रेस्तु विविधे सौरै ऋग्यजुः संभवे उपस्थाय महायोगं देवदेवं दिवाकरं कुरवीत प्रणतिं भूमौ मूर्ध्ना तेनैव मन्त्रतः ॐ खद्योताय च शान्ताय कारणत्रयहेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे त्वमेव ब्रह्म परम मापो ज्योतिरसोऽमृतं भूर्भुवः स्वस्त्वमोङ्कारः शर्वरुद्रः सनातनः पुरुषः सन्महोऽन्तस्थं प्रणमामि कपरदिनं त्वमेव विश्वं बहुधा जातयज्जायते च यत् नमो रुद्राय सूर्याय त्वामहं शरणं गतः प्रचेतसे नमस्तुभ्यं नमो मीढुष्टमायते नमो नमस्ते रुद्राय त्वामहं शरणं गतः हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः अंबिकापतये तुभ्यं उमायाः पतये नमः नमोस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने विलोहिताय भर्गाय सहस्राक्षाय ते नमः नमो हंसाय ते नित्य मादित्याय नमोस्तु ते नमस्ते वज्रहस्ताय त्र्यंबकाय नमो नमः प्रपद्ये त्वां विरूपाक्षं महान्तं परमेश्वरं हिरण्मये गृहे गुप्तमात्मानं सर्वदेहिनां नमस्यामि परम ज्योतिर्ब्रह्माणं त्वां परां गतिं विश्वं पशुपतिं भीमं नरनारी शरीरिणं नमः सूर्याय रुद्राय भास्वते परमेष्ठिने उग्राय सर्वभक्षाय त्वां प्रपद्ये सदैव हि एतद्वै सूर्यहृदयं जप्त्वा स्तौमनुत्तमं प्रातः कालेऽथ मध्याह्ने नमस्कुर्याद्दिवाकरम् इदं पुत्राय शिष्याय धार्मिकाय द्विजातये प्रदेयं सूर्यहृदयं ब्रह्मणा तु प्रदर्शितं सर्वपापप्रशमनं वेदसारसमुद्भवं ब्राह्मणानां हितं पुण्यं वृषिसङ्गैर्निषेवितम् अथागम्य गृहं विप्रः समाचम्य यथाविधि प्रज्वाल्य विहिनीं विधिवा जुहुयाज्जातवेदसं ऋत्विकपुत्रोऽथ पत्नी वा शिष्यो वापि सहोदरः प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि पवित्रपाणिः पोतात्मा शुक्लाम्बरधरः शुचिः अनन्यमानसो वहनिं जुहुयात् संयतेन्द्रियः श्री आदित्याष्टकम् उदयाद्रिमस्तकमहामणिं लसत् कमलाकरैकसुहृदं महोजसं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनं तिमिरापहारनिरतं निरामयं निजरागरञ्जितजगत्त्रयं विभुं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनं दिनरात्रिभेदकरमद्भुतं परं सुरवृन्दसंस्तुतचरित्रमव्ययं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनं श्रुतिसारपारमजरामयं परं रमणीयविग्रहमुदग्रो रोचिसं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनं शुकपक्ष्यतुण्डसदृशा विश्वमण्डलम् अचलावरोह परिगीतसाहसं
गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनं श्रुतितत्त्वगम्यखिलाक्षिगोचरं जगदेकदीपमुदयास्तरागिणं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनं श्रितभक्तवत्सलमशेषकलमशं क्षयहेतुमक्षयफलप्रदायिनं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनम् अहमन्वहं सतुरगक्षताटवी शतकोटिहालकममहामहीधनं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनम्